ओं श्रीगुरुभ्यो नमः। हरः ओं। अथ दुर्गासूक्तम्। ॐ जातवेदसे सुनवामसो ममराति यतो निदहति वेदः स नः पर्ष्यतति दुर्गाणि विश्वा नामेव सिन्धुं दुरिताद्यग्निः तामग्निवर्णां तपसां ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलानवुर्वी भवातोकायतनयाय संज्ञोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननावाता दुरितातिपर्षे अग्ने अत्रिवन्मनसा गृणानोऽस्माकं भोद्यपितातनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं हवेम परमात्सदस्ताथ स नः पर्ष्यतति दुर्गाणि विश्वा क्षामद्धेवो अतिदुरिताद्यग्निः प्रश्नोषि कमीढ्यो अध्वरेषु सनाश्च ओथ नव्यस्य सत्सीं साञ्चा आग्न्यं तनुवं पिप्रयस्मास्मभ्यं च सौभगमायजस्व घोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्तां कात्यायनाय विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गे प्रचोदयात्।